कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ दशमस्कन्धः अथैकत्रिंशोऽध्यायः। गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रजा श्रयत इन्दिरा शश्वतत्रहि दैतप्रेष्यतां दीक्षितावकास्त्वयि धृतासवस्त्वां विचिन्वते शरदुदासये साधुजातसात् सरसिजोदरा श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदनिघ्नतो निह किं वद विषजलाप्ययात् व्यालराक्षसात् परसमारुतात् वैद्युतान्नलात् विषमयात्मजात् विश्वतो भयात् वृषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् अखिल देहिनाम् अन्तरात्मदृक् विघ्नसार्थितो विश्वगुप्तये सखौ देवान् सात्वतां कुले विरचिता भयं वृष्णिधुर्यते चरणमीयुषां संसृतिर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकराग्रहं व्रजजनार्तिहं वीरयोषितां निजधनस्मया ध्वंसनस्मिता निजसखे भवात् किङ्करिस्मनो जलरुहाननं चारुदर्शया प्रणतदेहिनां तापकर्षणं त्रिरसरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं क्रीडकुचेषु नः क्लिन्दिरीक्षयम् मधुरया गिरा वैभुवाख्यया बुधमनोज्वया पुष्करे क्षणा विधिकरीरिमा वीरमुह्यते रदरसेतुना प्यायस्वन तव कथामृतं तत्सजीवनं कविभिरीडितं कर्मसापहं श्रवणमङ्गलं श्रीमदाकथं भुवि गृह्णन्ति ते भूरिदा जनाः प्रसिद्धं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं राशिसंविदो यारिदिस्पृशः कुहकनो मनः चोदयन्ति चलसि यद्व्रजात् चारयन् पशून् नलिनसुन्दरां नापते पदां शिरतृणाङ्कुरैः सीदते तेना कलिलतां मना कान्तगाच्छते दिनपरिचये नीलकुन्तलैर्वनरुहाननां बिभ्रदावृतां धनरजस्वलां दर्शयन् मुहुर्मनसि न स्मरां वीरयाच्छसे प्रणतकामदां पद्मजार्चितां धरणिमण्डनां देहमापदे चरणपङ्कजां सन्तमं च ते रमणनस्तने स्वर्पयादिहान् सुरतवरधनां शोकनाशनां स्वरितवेणुना सुष्ठुचुम्बिताम् इतररागवी स्मरणं नृणां पितरवीरनास्तेधरामृताम् अतति यद्भवानन्निकाननां त्रुटिजायते त्वामुपास्यताम् कुटिलकुन्तलां श्रीमुखं च ते जडौदीक्षतां पद्मकेत्रिसां पतिसुतान्वया भातृबान्धवानतिविलङ्घ्यते त्यच्युतागता गतिविदस्तवो गीतमोहितः कितवयोषिता कष्टजोतिषे राशिसंविदां मृच्छयोदयां प्रासिताननां प्रेमदीक्षणां प्रियधुरश्रियो वृक्षधामते मुहूर्ते स्पृहा मुह्यते मना व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्रलां विश्वमङ्गलां तदमनर्चना त्वद्गृहात्मनां स्वजनरिद्रुजां यन्निसूदनं यत्ते सुजातचरणां गुरुहं स्तनेषु भीतासनै प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यथतेन किं स्वेत् कुरुतादिभिर्भ्रमति धीर्भवदायुषान्नः
ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम एकत्रिंशोत्सवः।